नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकं पतिमून हिरण्याक्षवधम् हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्दं सांवर्ते पयसि निजंघा परिमिते भवद्भक्तो गत्वा कपडपडुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलम् विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति स मुनिनादर्शितपधो भवन्तं सम्प्रावद्धरणिधरमुद्यं अहो आरण्योऽयं मृग इति हसन्दम् बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्टा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुं कदा मृधविधु गदा पाणौ दैत्ये त्वमभिः गृहीतो न दगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियदा रणालोकौत्सुक्यान्मिलति सुरसङ्घ्ये द्रुतममुं निरुन्ध्याः सन्ध्यादः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायां दिदि भुवो गदाघादाद् भूमौ झटिति पतितायामहो मृदुस्मेरास्यस्त्वं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे तदह शूलं कालप्रदिमरुषि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् मुष्ट्या स खलु विदुदं स्त्वां समतनोद्गलन् मायास्त्वयि किल जगन्मोहनकरीः भवक्रज्योतिष्कणलवनिपातेन विधुतेन ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृदिभिरभिग्नन्दमसुरम् पादाङ्गुष्ठेन श्रवणपदमूले निरवधि महाकायः सोऽयं तव चरणपादप्रमथितो गणद्रक्तो वक्त्रादपदृशिभिः श्लाघितः दिः तदा त्वामुद्दामप्रमदभरविद्योदिहृदया मुनीन्द्रा सान्द्राभिस्तुतिभिरनुवन्नध्वरतनु त्वचि चन्दो रोमस्वपि कुशगणश्चक्षुषि हृदं सृगपि वदने चोदर इडा ग्रहाजिह्वायां ते परपुरुष कर्णे च चमसा विभो सोमो वीर्यं वरद गळदे चेप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमना महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुखरसविहारी मधुरिपो निरुन्ध्या रोगं मे सकलमपि वाता